श्रीराजराजेश्वरी देवताय नमः बेशाय नमः शक्ते नमः सेवकाय नमः ओम श्रीराजराजेश्वरी देवतानुग्रहेण इंद्रपालजगोत्रोद्भवस्य अप्तूरु सुजनस्य सहकुटुंबस्य क्षेमस्थैर्य विजय वीर्य अभयायु आरोग्यसिद्ध्यर्थं धनकनकवस्तुवाहनादिफलाव्याप्तिसिद्ध्यर्थं अष्टलक्ष्मी कटाक्षफलाव्याप्तिसिद्ध्यर्थं राजद्वारे राजमुखे व्यवहाराणां सर्वत्राणां सर्वावस्थानां विजयपरम्परप्राप्तिसिद्ध्यर्थं अस्मिन् मनोवाञ्छिता अस्य दाम्पत्यानाम् अन्योन्य अनुकूलता दाम्पत्यसिद्ध्यर्थम् अस्मिन् पीडिता सर्वदुष्टग्रहदोषपरिहारद्वारा शुभफलप्राप्तिसिद्ध्यर्थं यथाशक्तेन ये षोडशी विधानेन ये हवनाख्यं करिष्ये। ओम अस्य श्रीगलितावरभट्टादिकासेमसंहासने श्रीराजराजेश्वरीदेवतामहामन्त्रस्य दक्षिणामूर्तिभ्यो नमः। पंकजसदसे नमः श्रीराजराजेश्वरीदेवताय नमः ऐं बीजाय नमः सौशक्ते नमः क्लीं कीलकाय नमः मम चतुर्भुजपुरुषार्थसिद्ध्यर्थं श्रीराजराजेश्वरीदेवता करुणाकटाक्षफलाव्याप्तिसिद्ध्यर्थं यथाशक्तेन ये हवनाख्यं करिष्ये। ऐं मंगुष्ठाभ्यां नमः क्लीं दक्षिणेभ्यो नमः सौमध्यमाभ्यां नमः सौहामकाभ्यां नमः क्लीं कनिष्ठिकाभ्यां नमः ऐं कवचालकपृष्ठाभ्यां नमः ऐं हृदयाय नमः क्लीं शिरसे स्वाहा सौः शिखायै वषट् सौः कवचाय ओं क्लीं नेत्रस्वाय ऐं अर्थाय फट् ॐ ह्रीं ॐ भूर्भुवस्युवरों इति दिग्बन्धः ध्यानम् अरुणां करुणां तरङ्गिताक्षं मृदपाशाङ्कुशपुष्पभावजापाम् अनिमादिविरावृतां मयूकै अहमिज्ये विभावये भवानीं ध्यायेत् पद्मासनस्तां विदितवदनां बद्धवत्साय राक्ष्यं हेमाभां पीतवस्त्रां करकलितरसध्येम पद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुनुतां सर्वसम्पत्प्रदात्रीम् क्लीं सकुङ्कुमविलेपनां मलिकचुम्बिकस्तूरिकां समन्वहसुदेक्षणां दशरथावपाशाङ्कुशाम् अशेषजनमोहिनीं अरुणमाल्यभूषाम्बरां जपाकुसुमभासुरां जपविधौ स्मरेत् अम्बिकां श्रीराजराजेश्वरीं नमाम्यहम्।